श्रीमन्महारमासेन वीर वेंकट सत्यनारायण स्वामी देवराभ्यो नमो नमः प्राणप्रतिष्ठापन सिद्धिरस्तु अक्षतल తీసుకొని 5 సార్లు వేయండి కలశం దగ్గర గౌరవం దగ్గర స్వామి దగ్గర स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्वस्तिरासनं कुरु हर पुष्पेन आवाह्य पुष्प नमस्कार ओम सत्यदेवाय नमः ओम शांताकारं बुधगदयनं पद्मनाभं सुरेशो विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिरुध्यानगम्यो वन्दे विष्णुं भोभयहरं सर्वलोकैकनाथो ओम इदं विस्तरविचक्रमे त्रयधां तदेवर समूढमस्य पाकं सुरे ओम वहादानमूर्त्यैर्दातना महेरणारक्षरे योगस्वरं मूर्सर्चने महेरणारक्षरे योगस्वरमोरदः तस्य भार्यरेणः वदरेर्वमादरः तस्मारङ्गमामो यस्य क्षराजनवर आपोजनयधादनः श्रीमन्महारत्यनारायणस्वामिदेवताभ्यो नमो नमः शुद्धोदकस्नानं समर्पयामि वस्त्रयुग्मं समर्पयामि वस्त्रयुग्मार्थम् अक्षरान् समर्पयामि विष्णुपत्नी धीमहि तन्नो लक्ष्मीः प्रचोदयात् ओं गणाम्बिकाय विद्महे महादेवाय धीमहि तन्नो गौरीः प्रचोदयात् श्रीमन्महा लक्ष्मीनारायणस्वामी देवताभ्यो नमो नमः ध्यानं समर्पयामि मरलाक्षतलिस्तनम् ओम अविवस्रा सुवसनानुष्याविरेण सुदगाः पूजमानः अभिरन्द्रावर्तवेनो हिरण्या विश्वा रजना देवदोमः श्रीमन्मः लक्ष्मीनारायणस्वामी देवताभ्यो नमो नमः वस्त्रयुग्मं समर्पयामि वस्त्रयुग्मार्थम् अक्षरान् समर्पयामि सदक्षिणावरदेर्ताम्बूलं समर्पयामि ताम्बूलार्थमक्षरान् समर्पयामि ओम हिरण्यपात्रं मरोह पूर्णं ददाति मरव्योसानीति एकदा ब्रह्मण भारते एकदे विद्वान् आयुष्येजो ददाति साम्राज्यं भोजो स्वराज्यं वैराज्यं पारमेष्टिकं राज्यं महाराज्यमाधिपत्य अयगं समुत्तवर्याय सर्वो मा सर्वाजित धाता पराध श्रीमन्महालक्ष्मीनारायणस्वामी देवताभ्यो नमो नमः आनन्दकर्पूरदीप्यमङ्गलनीराजनं सन्धर्जयामि यदा नमस्करोमि ते श्री लक्ष्मीनारायणस्वामिवारिकी जय ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ఓభోద్భవస్వరాభవో చేతినమ్మ సార్ మీ తమిళ పాపలు తీసుకొని కలుషం లోపల కుడివైపు కలపండి 3 సార్లు ఓం గంగే యమునే కృష్ణ నమస్కారం शुभाभ्यां सवेदोवने मुहूर्ते रेमन्महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय प्राराब्धे स्वेरवराकल्पे वैवस्वरमन्वन्तरे कलियुगे पुनोपारे रम्भोद्भीपे भगवानस्य स्वगृहेण श्रीमन्महालक्ष्मीनारायणस्वामी देवता दिव्या पूजा सन्निधौ अस्मिन् वर्तमानव्यवहारिका चान्द्रमानेन स्वस्ति श्री प्रभातिष्ठीरं वत्सराणां मध्ये श्री क्रोधिनाम संवत्सरे उत्तरायण महापुण्यकाले वसन्तऋतौ चैत्रमासे कृष्णपक्षं न्यावाड्यं ज्ञानदो वासरोर्वासरे शुभवासरे नवनोगे शुभकरणे एवंगना विरेर्विष्टायां सुवर्णिदो श्रीमान् श्रीमदा गोत्रोद्भवस्य गोत्रोद्भवायां पगिडिपाल गोत्रोद्भवस्य इदमानस्य नामधेयस्य कापुकाल श्रीनाथ नामधेयस्य तद्धरतमेधस्य वासवी नामधेयस्य पुत्रीणां नामधेयस्य दीक्षश्री नामधेयस्य सह कुटुम्बानां नमस्कार हरि ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः गुरवे सर्वलोकानां विदसे भुवलोकिनां विधये सर्वविद्यानां दक्षिणामूर्तये नमः मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः अक्षतल विनम्र इकडे दीक्षा इकडे नारायण परः नारायण परं ब्रह्मा तत्त्वं नारायण परः नारायण परो ध्याता ध्यानं नारायण परः
यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते विव अन्तर्बहितरत् सर्वं व्याप्य नारायणस्थितः शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्षो लक्ष्मीनारायण स्वामिने नमो नमः शरणं मम नमस्कारं చేసుకొని श्रीमन्महालक्ष्मीनाथमृतान विस्वारुतेन मित्र वरुणासदेदे वस्त्रालंकार मुहूर्तस्तु मुहूर्तो अस्तु एतस्य मुहूर्तकालेन सूर्यादीनां नवानां ग्रहाणां हेदे प्रात्यन्तानुकूल्यता फलसिद्धिरस्तु शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते శ్రీనాథు నీ దగ్గర కాటన్ టవల్ ఉంటది కదా పంచలాంటి పై పంచి ब्राह्मण पौरुजय बुद्धरेदो ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरते यावदेर्वै देवता स्याः सर्वा वेदविदे ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्न श्रीलङ्कीर्तते देवदेव देवताः प्रीणाते पर्याप्त्यानन्तराजाय सर्वस्तोमेतरात्तमुत्तरमहर्भवते सर्वस्याप्ये सर्वस्य सर्वमेव तेनाप्नोति सर्वं जयते शतं देव शरदो वर्धमानः इत्यपि निगमो भवति शतमिति शतं दीर्घमायुः मरुतेन वर्धयन्ते शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्ने यदस्मिन् यदते ममर्पदेन्द्रावते मवति वावः अजं मूर्धा परमेष्टे सुवर्चाः समानाना उत्तमश्लोको अस्तु अर्चदा भवति शतायुः आयुष्येवेन्द्रिये प्रतिष्ठते शतमनन्तं भवति शतमैश्वर्यं भवति धनमध्यर्धनं वायुर्धनं सूर्योधनं वसुः श्रीमन्महापार्वती परमेश्वर देवता संपूर्ण कृपा सिद्धिद्वारा वन्दो महन्तो न गृह्णन्तो श्रीमन्महालक्ष्मीनारायण स्वामिने ओम फलं मनोरथफलं सफलं सपुत्रगोत्राभिवर्धनं महन्तो न गृह्णन्तो तथास्तु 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 शतमानं भवति शतमानं भवति शतायुः पुरुषशतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठते शतमनन्तं भवति शतमैश्वर्यं भवति हेलो हेलो మా స్వీట్ తీసుకోండి ఒక స్వీట్ పెట్టండి ఇదేనా పెట్టమంటావు దేశమ్మా అదే ఆహా కలాకండ్ వెళ్ళండి మీరు ముందు మల్లది सर्वार्थदादिके शरण्ये भगे देवी नारायण नमोस्तुते विश्वमङ्गलमाङ्गल्ये विश्वविद्याविनोदिने विश्वरञ्चारबीजानं श्रीमहालक्ष्मी नमोस्तुते कनकदनं श्रीमन्महादेवताभ्यो नमो नमः आनन्दकर्पूरदिव्यमङ्गल नीराजनं सन्धरसयामि I wish Madhu mummy was here, then I would get the blessing of riches. ఇదిగో మధు మమ్మీ ఈ అక్షంత కూడా వేస్తుంది మధు మమ్మీ ఇదిగో నువ్వు Together.